सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च
प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तार महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहम् सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तु ते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तार महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहम् सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तु ते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तार महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहम् सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तु ते सप्ताश्वर्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तार महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ज्ञानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहम् सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तु ते
शप्ताश्वत्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ध्यानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वत्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ध्यानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वत्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं तं सूर्यजगतांनाथं ध्यानविख्यानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहं सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्वत्थमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यप्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यप्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यप्रणमाम्यहं ब्रह्मितं तेजः पुञ्ज च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यप्रणमाम्यहं बन्धुपुष्पशङ्काशं
हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यप्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यप्रणमाम्यहं। तं सूर्यजगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यप्रणमाम्यहम्।